ओम पृथ्वी त्वाय धृता लोका देवी त्वाय विष्णु देवता त्वाय स्वधर्मा देवी पवित्र पुरुष स्वासनम। ओम दोनों हाथ एक। ओम वर्ण स्वर्ण सत्सम वर्ण सरित सदमासी ओम गंगे स्वप्न गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले संसनिधि कुरु सर्व समुद्रा सारी दक्षानी जलदा नदा। ओम याफलो नदी याफलो मापो स्वाय स्वानी बृहस्पति बृहस्पति स्थानो उच्च शोला चक्रम डाल लक्ष्मण जल डालो। ओम खड़ा हो डाल। ओम वर्ण स्वर्ण सत्सम वर्ण सरित सदमासी ओम गंगे स्वप्न गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले संसनिधि कुरु सर्व समुद्रा सारी तीर्थानि जलदा नदा। ओम भूरस निचवम हाथा सटाव एकम। ओम भूरसी भूरसी भूमिरसी दितति शिवसदाय उरस धरति त्रिपुटी मायांची चतुर्थवा पायसी ओम अजिक कलश मातवाय शांति वंद पुनरुद्धात भक्ति उद्धारे पायसी पूर्वादि शांति ओम नाना सुमंत पुष्पाणि यथा करो ध्वनि। ओम ओम ज्योति ज्योति अग्नि ज्योति रवि चंद्र ज्योति सूर्य ज्योति सर्वोच्च ज्योति गणन संकल्प परमहंग करिए। ओम मानस के मानस्तानि आयुष्मान संकल्प कर्मांग करिए। ओम चतुर्थम समाप्तम दित्यं च स्वपूजितं निराजन वासंतुष्टं मातें माते।